वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य अचः परस्मिन् पूर्वविधौ इति सूत्रे आदेशलक्षणप्रतिषेधः, स्थानिवत्वसमर्थनं, पूर्वमात्रस्य विधिः इत्येतान् अंशान् अध्यापयामि। अस्य पाठ्यांशस्य मुख्याः अंशाः भवन्ति आदेशलक्षणकार्यस्य प्रतिषेधो वक्तव्यः इति। आदेशप्रयुक्तं कार्यं प्राप्नोति तस्य प्रतिषेधः वक्तव्यः। वायुवोः इत्यादौ लोपोव्योर्वलि इत्यादिकं प्राप्नोति तस्य प्रतिषेधः वक्तव्यः इति एकः अंशः। द्वितीयः अंशः स्थानिवद्वचनम् अनर्थकम् इति। कुतः? अचः परस्मिन् पूर्वविधौ इति सूत्रेण स्थानिवत्वं नोच्यते, किन्तु शास्त्रासिद्धत्वम् उच्यते। परनिमित्तः अजादेशः असिद्धः भवति इति। अस्मिन् पक्षे दोषाः उक्ताः। एवं सूत्रारम्भपक्षः उक्तः। अनयोः मध्ये महान् विचारः प्रवृत्तः। तृतीयः अंशः असिद्धत्वमात्रेण निर्वाहमुक्त्वा ततः स्थानिवत्वं समर्थयति। परनिमित्तः अजादेशः स्थानिवत् स्यात् इति। चतुर्थः अंशः पूर्वस्य व्यथौ कर्तव्ये इत्युक्तं पूर्वशब्दः व्यवहितार्थकः भवति, अव्यवहितार्थकोऽपि भवति। अतः अनन्तरस्य विधिं प्रतिस्थानिवद्भावो वा आहोस्वित् पूर्वमात्रस्य, अर्थात् व्यवहितस्य अव्यवहितस्य च। अयमेकः अंशः। पञ्चमः अंशः यदि अव्यवहितार्थकत्वं तर्हि एक अननुदात्ते द्विगुस्वरे गति निघाते च स्थानिवत्वं वक्तव्यम् इति। अन्तिमः अंशः पूर्वशब्दः व्यवहित अव्यवहित साधारणः इत्यभिप्रायेण अन्तिमः अंशः विचार्यते। एते अस्य पाठ्यांशस्य मुख्याः अंशाः। उपोद्घातः। अचः परस्मिन् पूर्वविधौ परनिमित्तः अजादेशः स्थानिवत् स्यात् पूर्वस्य विधौ कर्तव्ये इति। पूर्वं किं सिद्धान्तितं? पूर्वपरयोः विधिर्न पूर्वमात्रस्य विधौ इति सिद्धान्तः उक्तः। तदनन्तरं शङ्का क्रियते, स्थानिनि यद्भवति तदादेशेऽपि भवति भवतु, परन्तु आदेशप्रयुक्तकार्यं प्राप्नोति। उदाहरणार्थं वायुवोः इति उदाहरणं स्वीकुर्मः। वायुवोस् यनादेशः कृतः। वायुवोस् अत्र यकारस्य वल् परत्वेन वर्तते, स्थानिवत्वेन वार्यते। परन्तु स्थानिवत्वेन वारणेऽपि अत्र स्वाश्रयं वल्त्वं वर्तते। उकारस्य स्थाने
यनादेशेन वकारः कृतः। अतः आदेशप्रयुक्तं कार्यं प्राप्नोति तस्य प्रतिषेधः वक्तव्यः इति शङ्का कृता। शङ्का परिह्रियते। अचः परस्मिन् इति सूत्रेण स्थानिवत्वं नोच्यते, किन्तु असिद्धत्वम् अनेन सूत्रेण प्रतिपाद्यते इति। अर्थात् अचः परस्मिन् पूर्वविधौ परनिमित्तः अजादेशः असिद्धः भवति। पूर्वं किमुक्तं? स्थानिवद् भवति इत्युक्तम्। इदानीं यथा पूर्वत्र सिद्धं तद्वत् इदमपि असिद्धबोधकम् असिद्धत्वबोधकं भवति। अजादेशः असिद्धः भवति इति। एवञ्च वायु वोस् यनादेशः कृतः, आदेशस्य असिद्धत्वम्, आदेशस्य असिद्धत्वेन वकारस्य आदेशस्य अभावेन यणादेशस्य प्रसक्तिः नास्ति इति। अत्र दोषः वार्यते। तथापि यदि अनेन सूत्रेण असिद्धत्वं बोध्यते, यदि इदम् असिद्धवचनं चेत् तर्हि उत्सर्गलक्षणानामनुदेशः इति शङ्का क्रियते। उत्सर्गलक्षणानामनुदेशः, उत्सर्गः नाम स्थानि, स्थानिलक्षणानाम् अर्थात् स्थानिप्रयुक्तस्य कार्यस्य अतिदेशः वक्तव्यः इति शङ्का क्रियते। एकम् उदाहरणं, पट्व्या पटु ई आ, बहुवारम् एतदुदाहरणम् उपपादितं। पटु ई आ पदस्य विभज्यान्वाख्यानपक्षे ओतो गुणवचनात्, ततः तृतीया विभक्तौ एकवचनं पटु ई आ एवं वर्तते। तदानीं पर यनादेशः भवति। पटु इत्यत्र उकारः वर्तते, ई तस्य यनादेशः कृतः आ इति अचम् आश्रित्य, तर्हि पटु य आ भवता किमुक्तम्? असिद्धत्वम् उक्तं। भवतु यणादेशस्य असिद्धत्वम्। तथापि स्थानिप्रयुक्तं कार्यम् अत्र न प्राप्नोति। अतः पट्व्या पूर्वयनादेशः न प्राप्नुयात्। अयं दोषः। कस्मिन् पक्षे? असिद्धत्वपक्षे। उत्सर्गलक्षणानामनुदेशः इति शङ्का कृता। अयं वदति स्थानिप्रयुक्तमपि आदेशस्य असिद्धत्वे असिद्धत्वं भवतु, स्थानिप्रयुक्तं कार्यं भवत्येव किल इत्युक्तौ तत्र उच्यते देवदत्तहन्तृहतन्यायः। देवदत्ते हते तद्धन्तरि हतेपि देवदत्तस्य उन्मज्जनं न भवति। इदानीं पटु ई आ आदेशः कृतः, तर्हि तस्य असिद्धत्वम्, असिद्धत्वे स्थानिनः दर्शनमेव न भवति। अतः कथम् इति तत्र पुनः शङ्का कृता। तदनन्तरं तस्य समाधानम् उक्तम्। एवं
అసిద్ధవచనేన నిర్వాహముక్త్వా స్థానివత్వం తత్ర సమర్థితం వర్తతే. అసిద్ధవచనేన అసిద్ధం భవతి, తథాపి తత్ర స్థానిప్రయుక్తం కార్యం ప్రాప్నోతి ఇతి సమర్థ్య తదనంతరం తత్ర దోషముక్త్వా స్థానివత్వం సమర్థయామాస. ఇదం అసిద్ధవచనం న అనేన స్థానివత్వం బోధ్యతే ఇతి. తతః కిముక్తం అచః పరస్మిన్ పూర్వవిధౌ అయమన్యః అంశః. పూర్వశబ్దः వ్యవహితే వర్తతే అవ్యవహితేపి వర్తతే. అతః వ్యవహితార్థకో వా అవ్యవహితార్థకో వా ఇతి విచారः కృతः. ఏతే సర్వేపి అంశాः అత్ర పాఠ్యాంశే ప్రస్తూయంతే. అచః పరస్మిన్ పూర్వవిధౌ పరనిమిత్తః అజాదేశः స్థానివత్ స్యాత్ పూర్వమాత్రస్య విధౌ కర్తవ్యే ఇతి. తర్హి పరనిమిత్తః అజాదేశः స్థానివత్ భవతి, పూర్వస్య విధౌ కర్తవ్యే. అనేన కిం లభ్యతే? స్థానిని సతి యద్భవతి తదాదేశేపి భవతి. స్థానిని సతి యన్న భవతి తదాదేశే న భవతీతి నాస్తి. స్థానివత్వం అనేన ఉచ్యతే. భవతు వాయువోః వాయువోస్ యనాదేశः కృతः. వాయువోః యకారస్య నామ యనాదేశేన నిష్పన్నస్య యకారస్య వల్పరత్వం వర్తతే. తదానీం లోపోవ్యోర్వలి లోపః ప్రాప్నోతి. స్థానిప్రయుక్తం స్థానిత్వత్వం భవతు నామ, పరంతు ఆదేశప్రయుక్తం న వార్యతే. తర్హి యలోపః ప్రాప్నోతి. తద్వారణాయ ఆదేశలక్షణ ప్రతిషేధః. ఆదేశప్రయుక్తం యత్ కార్యం వర్తతే తస్య కార్యస్య ప్రతిషేధः వక్తవ్యः ఇతి దోషः ఆపతతి. తస్య దోషస్య వారణం కార్యం. కథం వార్యతే? అనేన సూత్రేణ స్థానివత్వం న బోధ్యతే కింటు అసిద్ధత్వం బోధ్యతే. పరనిమిత్తః అజాదేశः అసిద్ధः భవతి ఇతి. యది అసిద్ధత్వం వాయువోస్ తత్ర యణాదేశస్య పూర్వస్య విధిం ప్రతి అసిద్ధత్వేన యకారः నాస్తి. తర్హి వల్పరత్వాభావేన తత్ర లోపోయోర్వలి ఇత్యస్య ప్రసక్తిః నాస్తి. కస్మిన్ పక్షే వార్యతే అయం దోషः? అనేన సూత్రేణ అసిద్ధత్వం బోధ్యతే ఇతి పక్షే. ఏవంచ పరనిమిత్తః అజాదేశः అసిద్ధः భవతి ఇతి అసిద్ధత్వం అనేన బోధ్యతే ఇది వక్తవ్యం ఇత్యుక్తం కేనచిత్. యది అసిద్ధవచనాత్ సిద్ధం ఇత్యుచ్యేత తర్హి ఉత్సర్గలక్షణానాం అనుదేశః. ఉత్సర్గలక్షణానాం ఉత్సర్గः నామ స్థాని స్థానిప్రయుక్తకార్యస్య అతిదేశः వక్తవ్యः ఇతి. పట్వ్యా పటు ఓతో గుణవచనాత్ నీష్ ప్రత్యయః తదనంతరం టాప్ ప్రత్యయః పదావధిక
विभज्यान्वाख्यानपक्षे पटु ई आ परयनादेशः पूर्वं प्राप्तः पटु यु आ भवता किमुक्तम् असिद्धं भवति इत्युक्तम्। तर्हि यकारस्य असिद्धत्वं तावन्मात्रं वर्तते। तर्हि आदेशप्रयुक्तकार्यस्य तत्र वारणं जातं। स्थानिप्रयुक्तकार्यस्य अतिदेशः नास्ति, तर्हि पूर्वयनादेशः न प्राप्नुयात्। अतः पट्व्या इत्यादि सिद्ध्यर्थं स्थानिवत्वं वक्तव्यं। नाम स्थानिवत्वम् अपेक्ष्यते, असिद्धत्वमपि अपेक्ष्यते इति उत्सर्गलक्षणानामनुदेशः इति शङ्का कृता। असिद्धवचनम् इति पक्षे नाम अचः परस्मिन् इत्यनेन असिद्धत्वं बोध्यते इत्युक्तौ स्थानिप्रयुक्तकार्यस्य अतिदेशः वक्तव्यः इति। असिद्धवचनवादी समादधाति। पूर्वं किमुक्तं? यदि असिद्धत्वं बोध्यते तर्हि उत्सर्गलक्षणानाम् अनुदेशः इति। नाम स्थानिप्रयुक्तकार्यस्य अतिदेशः न प्राप्नोति इति। तदानीम् अयं नाम असिद्धवचनवादी समादधाति। ननु च एतदपि असिद्धवचनात् सिद्धम्, असिद्धवचनादेव एतत् सिद्धम् इति। असिद्धवचनात् असिद्धं भवति इत्युक्तम्। असिद्धं भवति, यकारः तत्र न दृश्यते, यकारः न दृश्यते परन्तु स्थाने तत्र वर्तते एव, स्थाने दृश्यते। अतः स्थानिप्रयुक्तं कार्यं तत्र भवत्येव इति। एवं स्थिते असिद्धवचनवादिनः उपरि पुनः आक्षेपः क्रियते। कथम् आक्षेपः क्रियते? भवता किमुक्तम्? असिद्धत्वमुक्तम्। असिद्धत्वे एतदपि सिद्ध्यति, नाम स्थानिप्रयुक्तकार्यमपि सिद्ध्यति इति। परन्तु अन्यस्य असिद्धवचनात् अन्यस्य भावः न, नाम अन्यस्य असिद्धत्वात् अन्यस्य प्रादुर्भावः न भवति। पटु ई आ परयनादेशः कृतः, परयनादेशस्य असिद्धत्वं, परयनादेशस्य असिद्धत्वे अन्यस्य प्रादुर्भावः कथं भवति? देवदत्ते हते तद्धन्तरि हतेपि उन्मज्जनं देवदत्तस्य न भवति। अतः असिद्धवचनात् स्थानिप्रयुक्तं कार्यं न सिद्ध्यति इति पट्व्या इत्यादौ पूर्वयनादेशः न सिद्ध्यति किल, तदर्थं स्थानिवत्वं वक्तव्यम् इत्युक्तम् असिद्धवचनवादिना। एवञ्च एतावता किमागतम्? असिद्धवचनवादिना किमुक्तम्? असिद्धवचनात् सिद्धम् इति। असिद्धवचनवादिनः उपरि स्थानिवचनवादी, स्थानिवत्ववचनवादी कथयति। किं कथयति? अन्यस्य असिद्धत्वे अन्यस्य प्रादुर्भावः न भवति इति। अतः स्थानिवद्वचनम् आवश्यकम्।
అసిద్ధత్వం చ ఆవశ్యకం ఇది కథయతి అసిద్ధవచనవాది. నామ పట్వ్యా ఇత్యేతత్ సిద్ధయే కిం వక్తవ్యం? స్థానివత్వం వక్తవ్యం. వాయువోః ఇత్యాదీనాం సిద్ధ్యర్థం అసిద్ధత్వం వక్తవ్యం. తస్మాత్ స్థానివద్వచనం అసిద్ధత్వం చ ఉభయం ఆవశ్యకం ఇది ఆక్షేపः ఆగతः. ఇదానీం ఉచ్యతే ఉభయం వక్తవ్యం ఇత్యుక్తం కిల. ఉభయం వక్తవ్యమిత్యుక్తౌ గౌరవం భవతి. స్థానివత్వం వక్తవ్యం అసిద్ధత్వం వక్తవ్యం ఇతి. తదనీం అసిద్ధవచనవాది స్వమతం సమర్థయతి. స్థానివద్వచనం అనర్థకం ఇతి. నామ పూర్వం స్థానివద్వచనవాదినా ఆక్షేపः కృతः కిల. కేన అభిప్రాయేణ ఆక్షేపः కృతः? అసిద్ధత్వం నామ కార్యాసిద్ధత్వం. అతః కార్యం అసిద్ధం భవతి ఇత్యుక్తౌ పునరుజ్జీవనం నాస్తి. అతః తస్మిన్ పక్షే పట్వ్యా ఇత్యాదౌ దోషः ఆపతతి ఇతి. పరంతు కార్యాసిద్ధత్వం న కింటు శాస్త్రాసిద్ధత్వం ఇతి. శాస్త్రం అసిద్ధం భవతి. కార్యాసిద్ధత్వ శాస్త్రాసిద్ధత్వ పక్షయోః కః సిద్ధాంతితః? శాస్త్రాసిద్ధత్వ పక్షః సిద్ధాంతితః. షత్వతుకోరసిద్ధః ఇతి. షత్వే తుకి చ కర్తవ్యే ఏకాదేశ శాస్త్రం అసిద్ధం స్యాత్ ఇత్యుక్తం భాష్యే. శాస్త్రాసిద్ధత్వం ప్రతిపాదితం. అతః శాస్త్రస్య అసిద్ధత్వేన నామ పూర్వయనాదేశ విధాయకం శాస్త్రం పరయనాదేశ విధాయకం శాస్త్రం. కుత్ర? పటు ఈ ఆ అత్ర. ఉభయోః శాస్త్రయోః ప్రవృత్తయోః పరయనాదేశ విధాయక శాస్త్రస్య అసిద్ధత్వం తర్హి పూర్వయనాదేశ విధాయక శాస్త్రం ప్రవర్తతే ఇతి. తదనీం స్థానివద్వచనవాది పునః ఆక్షేపం కరోతి విషమః ఉపన్యాసః ఇతి. భవతా కిం దృష్టాంతం కః దృష్టాంతః ప్రదర్శితः? షత్వతుకోరసిద్ధः ఇత్యత్రేవ ప్రకృతేపి శాస్త్రాసిద్ధత్వం ఇతి. భవతు శాస్త్రాసిద్ధత్వం స్వీకర్తుం శక్యతే. కదా స్వీకర్తుం శక్యతే ఇత్యుక్తౌ షత్వతుకోరసిద్ధः షత్వవిధాయకం సూత్రం అన్యత్, ఏకాదేశ శాస్త్రం అన్యత్. తత్ర శాస్త్రభేదः వర్తతే. పరంతు ప్రకృతే తథా నాస్తి. తదేవ నామ తస్మిన్ నామ పూర్వస్య యనాదేశస్య విధాయకం యుకో యనచి పరస్య యనాదేశ విధాయకం తదేవ శాస్త్రం. స్వస్మిన్ స్వస్య అసిద్ధత్వం కథం ఇది ప్రశ్నః. స్వస్మిన్ తదేవ ఉచ్యతే. యత్ర అన్యత్ అన్యస్మిన్ తత్ర అసిద్ధత్వం యుజ్యతే. పరంతు తదేవ నామ తస్మిన్ అసిద్ధం కథం భవతి? తస్య
అసిద్ధత్వం కథం ప్రతిపాదయితుం శక్యతే? ఇకో ఎణచి ఇతి శాస్త్రం తత్ర ఏకమేవ కుత్ర పట్వ్యా इति पुनः प्रश्नः आगतः। नाम असिद्धत्वात् पट्व्या इत्यत्र पूर्वयनादेशः सिद्ध्यति इति वक्तुं न शक्यते। शास्त्रासिद्धत्वम् आश्रित्य समाधानमुक्तम् असिद्धवचनवादिना। तदपि इदानीं प्रकृते निरस्तं वर्तते। विषम उपन्यासः इति किल पूर्वमुक्तम्। स्थानिवद्वचनवादिना असिद्धवचनवादी स्वकीयं मतं समर्थयति, स्वस्मिन् स्वस्य असिद्धत्वमपि भाष्यारूढम् इति। कथं स्वस्मिन् स्वस्य असिद्धत्वम् इत्युक्तौ चिनोलुक् इति किल सूत्रं। चिनः परस्य तशब्दस्य लुक् विधीयते। अपाचि चिनः परस्य तशब्दस्य लुक् तरप् प्रत्ययः क्रियते। द्विवचन विभज्योपपदे तरबीयसुनौ तरप् प्रत्ययः। ततः तरबन्तात् आम्, तरबन्तात् आम् किमेतत् इत्यादि सूत्रेण आम्। कथं वर्तते? अपाचितराम् इति। मध्ये तशब्दस्य लुक् कृतः। अपाचितराम्। अत्र केन सूत्रेण तशब्दस्य लुक्? चिनो लुक्। अपाचि लुङ् किल, चिलेः अपाचितराम्। एवं स्थिते तत्र चिलेः चिन् कृतः, चिनो लुक् तशब्दस्य लुक् कृतः। इदानीं त शब्दः मास्तु। यदि तशब्दः नास्ति, चिनः लुक्, चिनः परस्य प्रत्ययस्य लुक् भवति इत्यर्थः। तर्हि तराम् तस्यापि लुक् प्राप्नोति इति शंका कृता। तत्र पक्षद्वयं वर्तते। तराम् इति समुदायस्य लुक् वा अथवा प्रत्येकशः तर आम् क्रमशः प्रथमपक्षः स्वीकर्तुं न शक्यते। कुतः? तर इति प्रत्ययः भवति, तराम् इति समुदायस्य प्रत्ययत्वं नास्ति। अतः प्रथमपक्षः मास्तु। इदानीं क्रमशः तर, तर इत्यस्य लुक् कुतो न भवति इति शंका कृता। तदानीं तत्र उक्तं तशब्दस्य असिद्धत्वात्। त इत्यस्य लुक् कृतः, ता इत्यस्य लुक्, लुकः असिद्धत्वात् तत्र चिनो लुक् इति पुनः लुक् न भवति तशब्देन व्यवधानात् इत्युक्तम्। अर्थात् तशब्दस्य लुक् चिनो लुक्, तर इत्यस्य लुक् प्राप्नोति केन सूत्रेण? चिनो लुक्। अर्थात् तत्र एकमेव शास्त्रं वर्तते। तशब्दस्य चिनो लुक्,
तरा इत्यस्य लुक् चिनो लुक् स्वस्मिन् स्वस्य असिद्धत्वं प्रतिपादितम्। अतः स्वस्मिन् स्वस्य असिद्धत्वं घटते। एवञ्च पट्व्या इत्यादौ दोषः नास्ति इति स्वकीयं मतं समर्थितवान् असिद्धवचनवादी। ततः स्थानिवत्वं समर्थ्यते। कथं समर्थ्यते? काममतिदिश्यतां वा सत्य असत्यापि नेहभारोऽस्ति कल्प्यो हि वाक्यशेषः वाक्यं वक्तर्यधीनं हि इति भाष्यम्। काममतिदिश्यतां सत्य असत्यापि, सत् असत् उभयं भवतु। अर्थात् सत् स्थानिनि सति यद् भवति तदादेशेऽपि भवति, असत् स्थानिनि सति यन्न भवति तदादेशेऽपि न भवति, उभयोरपि अतिदेशः भवतु। नेहभारोऽस्ति, कुतः भारः? स्थानिवत्वम् अतिदिश्यते। किमर्थम् अतिदिश्यते? इष्टसम्पादनाय। इष्टसम्पादनं प्रकृते इष्टं किं वर्तते? प्रकृते स्थानिनि सति यद्भवति तत् आदेशेऽपि। लक्ष्यानुरोधेन स्थानिनि सति यन्न भवति तदादेशेऽपि न भवति। अतः पट्व्या स्थानिनि सति यद्भवति तदादेशेऽपि भवति। नाम स्थानिवत्वेन तत्र यणादेशः सिद्ध्यति। वायुवोः स्थानिनि सति यन्न भवति, स्थानिनि सति यन्न भवति लोपो योर्वलि लोपः न भवति, आदेशेऽपि न भवति। एवञ्च पट्व्या इत्यत्र दोषः नास्ति। एवं वायुवोः इत्यत्रापि दोषः नास्ति इति स्थानिवत्वं तत्र समर्थितं वर्तते। इदानीम् अन्यः अंशः पूर्वस्य विधौ कर्तव्ये स्थानिवद्भावः इत्युक्तं। पूर्वस्य पूर्वशब्दः व्यवहितार्थकः भवति, अव्यवहितार्थकोऽपि भवति। तत्र संशयः भवति, किं पुनः अनन्तरस्य विधिं प्रतिस्थानिवद्भावो वा आहोस्वित् पूर्वमात्रस्य, अर्थात् व्यवहिते अव्यवहितेऽपि कार्यं प्रवर्तते इति। उभयार्थकत्वं पूर्वशब्दस्य वर्तते। कथं वर्तते इत्युक्तौ लोके तथा व्यवहारः। अमीषां ब्राह्मणानाम् अन्त्यात् पूर्वः सः आनेतव्यः इति। अन्त्यात् पूर्वः तत्र अव्यवहितपूर्वः यः वर्तते स एव आनेतव्यः। मधुरायाः पूर्वं पाटलिपुत्रकं, मधुरायाः पूर्वतन प्रदेशे वर्तते पाटलिपुत्रकम् इति। मध्ये नद्यः वर्तन्ते, वनानि वर्तन्ते, एवं तत्र व्यवधानं वर्तते। तत्र मधुरायाः पूर्वं पाटलिपुत्रकम् इत्यादौ पूर्वशब्दः व्यवहितार्थकः। एवं रीत्या पूर्वशब्दः उभयत्र दृश्यते। प्रकृते आनन्तर्यं वा अथवा अविशेषेण वा इति प्रश्नः। कश्चात्र विशेषः इति। यदि अविशेषेण
इत्युच्यते अविशेषेण अविशेषेण इत्युच्यते तर्हि अयमन्यः पक्षः अव्यवहितार्थकत्वं यदि स्वीक्रियते तर्हि नाम पूर्वशब्दः अव्यवहितार्थकः इत्युक्तौ तदानीं दोषः उच्यते सर्व अननुदात्त द्विगुस्वर गति निघाताः गति निघातेषु उपसंख्यानम् इति पूर्व अननुदात्त एवं गति निघात द्विगुस्वर एतेषु उपसंख्यानम् प्रथमः कः एकाननुदात्त एकाननुदात्त अननुदात्त एकाननुदात्तः नाम उदात्तो वा स्वरितो वा तस्मिन् परे यः स्वरः उच्यते अनुदात्तं पदमेकवर्ज्यम् इति अनुदात्तः उच्यते तत्र स्थानिवत्वं वक्तव्यम् इति तत्र स्वरः वक्तव्यः स्थानिवत्वं वक्तव्यम् इति एकम् उदाहरणम् एक अननुदात्तस्य लुनीः लूयि धातोः लोट् मध्यमपुरुषैकवचनं सिप्रत्ययः सेर्ह्यपिच्च हि आदेशः श्ना प्रत्ययः लुना हि ईत्वम् ईहल्यघोः ईत्वे लुनीः इति अत्र हि इति प्रत्ययस्वरेण उदात्तः भवति आद्युदात्तः इति हकारोत्तरः यः इकारः वर्तते सः आद्युदात्तस्वरकः भवति लुनीः इति इदानीं लुनीः अत्र यनादेशः क्रियते लुनीह्यत्र इदानीम् अनुदात्तं पदमेकवर्ज्यं शेषनिघातः कर्तव्यः स्थानिवद्भावः कदा प्रवर्तते अव्यवहितार्थकत्वे प्रवर्तते अव्यवहितस्य पूर्वस्य कार्ये कर्तव्ये इदानीं लुनी नी इत्यत्र ईकारस्य अनुदात्ते कर्तव्ये तत्र स्थानिवत्वं भवति परन्तु लु इति व्यवहितः भवति तत्र अनुदात्ते कर्तव्ये स्थानिवत्वं नास्ति तर्हि तत्र अनुदात्तत्वं न प्राप्नोति तदर्थं व्यवहितस्थले स्थानिवत्वं भवति इति वक्तव्यम् अयम् एकः दोषः कस्मिन् पक्षे अव्यवहितार्थकत्वे अन्यः दोषः अव्यवहितार्थकत्वे द्विगुस्वरः न प्राप्नोति द्विगुस्वरे वचनं कर्तव्यम् इति पंचारत्निः पंचारत्न्यः रूपद्वयम् पंच अरत्नयः प्रमाणं येषां ते पंचारत्न्यः यदि एकवचनं पंचारत्निः पंच अरत्नयः प्रमाणं यस्य सः प्रमाणे तत्र मात्रच् प्रत्ययः तस्य लुक् पूर्वं तद्धितार्थे विषये तद्धितार्थोत्तरपदसमाहारे च इति सूत्रेण समासः कृतः प्रमाणे द्वयसच् दघ्नच् मात्रचः प्रत्ययः कृतः तद्धितप्रत्ययस्य
लक् कृतं लक् कृतः पंचारत्नि पंचारत्निः इगंत काल कपाल इगंत इगंतोत्तरपदे परे पूर्वस्य स्वरः भवति द्विगुस्वरः। इदानीम् अरत्नि इगंत शब्दः तस्मिन् परे पूर्वस्य द्विगुस्वरः अनुदात्तः भवति। तत्र विप्रतिपत्तिः नास्ति। पंचारत्नि बहुवचने जस् प्रत्ययः यणादेशे पंचारत्न्यस् पंचारत्न्यः तत्र पंचारत्नि यणादेशः कृतः पंचारत्न्यु इति जातम्। इदानीम् आदेशस्य स्थानिवत्वेपि कस्य स्वरः कर्तव्यः द्विगुस्वरः पंच तस्य स्वरः कर्तव्यः। परन्तु व्यवहिते वर्तते यनादेशतः पूर्वस्य नास्ति अरत्न इत्यनेन व्यवधानं वर्तते अतः द्विगुस्वरः न प्राप्नोति अव्यवहितार्थकत्वे। अयम् एकः दोषः द्विगुस्वरे स्थानिवत्वं वक्तव्यम् इति। एवं गतिनिघाते वचनं कर्तव्यम्। गतिनिघाते लुनीह्यत्र प्रलुनीह्यत्र प्र इत्यस्य निघातः कार्यः गतेः निघातः कर्तव्यः। लुनीह्यत्र यनादेशः कृतः परन्तु स्थानिवत्वम् अव्यवहितस्य पूर्वस्य कार्ये कर्तव्ये प्रवर्तते। इदानीं प्र इति व्यवहितः भवति तदानीं स्थानिवत्वं न प्रवर्तते तत्रापि स्थानिवत्वं वक्तव्यम् इति। एक अननुदात्ते द्विगुस्वरे गतिनिघाते च स्थानिवत्वं वक्तव्यम् इति अव्यवहितार्थकत्वे दोषाः उक्ताः। इदानीम् उच्यते अस्तु तर्हि पूर्वमात्रस्य अर्थात् पूर्वमात्रस्य व्यवहिताव्यवहित साधारणं व्यवहितस्य अव्यवहितस्य यदि व्यवहिताव्यवहित साधारणं स्यात् तर्हि अस्मिन् पक्षेपि दोषः उच्यते। कुत्र अवीवदत् वीणां परिवादकेन वादितवन्तं प्रयोजितवान् अवीवदत् वीणां परिवादकेन इति। अर्थात् निजन्तात् निच् निजन्तात् निच् ततः लुङ् उभयोः अपि निचोः नेरनिटि नेः अनिडादौ आर्धातुके परे नेः लोपः। अत्र निचम् आश्रित्य उपधावृद्धिः कृता वाद् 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 इति तत्र द्वित्वं कर्तव्यं। द्वित्वात् पूर्वं वाद् इ नाम च्लिप्रत्ययः च्लेः चङादेशः चङि द्वित्वं कर्तव्यं वाद् नौ चङ्युपधाया ह्रस्वः ह्रस्वः कर्तव्यः। ह्रस्वे कर्तव्ये ह्रस्वः कदा भवति चङ्परे नौ यदङ्गम् चङ्पर निपरकम् अपेक्ष्यते। प्रकृते द्वयोः निचोः लोपः कृतः
पूर्वनिचः यदि पूर्वनिचः यः लोपः कृतः तस्य स्थानिवत्वे तर्हि पूर्वनिच नाम प्रथमनिच व्यवधानात् नौचङ्युपधाया ह्रस्वः इति ह्रस्वः न प्राप्नोति। अयं दोषः। एवं द्वितीयः दोषः गुरुसंज्ञा च न प्राप्नोति। पित्तघ्नः श्लेष्मघ्नः पित्तं हन्ति। कर्मणि उपपदे अमनुष्यकर्तृके च टक् प्रत्ययः, हनधातोः टक् प्रत्ययः, गमहनजन उपधालोपः। एवं किं भवति? पित्तघ्नः उपधालोपे ह न नकारपरत्वेन होहन्तेः हकारस्य कुत्वं पित्तघ्नः, तस्य संबोधने पित्तघ्न इति रूपम्। इदानीं पित्तघ्न व्यवहिताव्यवहित साधारणः पूर्वशब्दः, तदानीम् उपधालोपस्य स्थानिवत्वे संयोगः नास्ति। संयोगे परे गुरुसंज्ञा, इदानीं गुरुत्वं नास्ति, तदानीं गुरोरनृतः अनञ्चस्याप्येकैकस्य प्राचाम्। अत्र प्लुतः न प्राप्नोति, पित्तघ्न प्लुतः न प्राप्नोति। अयं दोषः। कुतः? गुरुसंज्ञायाः अभावात् इति पूर्वमात्रस्य इत्युक्तौ दोषाः उक्ताः। पूर्वमात्रस्य विधौ कर्तव्ये, पूर्वमात्रस्य विधौ कर्तव्ये स्थानिवद्भावः इत्युक्तौ दोषद्वयमुक्तम्। इदानीम् उच्यते ननु च यस्यापि अनन्तरस्य विधिं प्रतिस्थानिवद्भावः तस्यापि अनन्तरलक्षणः विधिः संयोगसंज्ञा विधेया इति। अव्यवहितार्धकत्वे दोषद्वयमुक्तम्। पूर्वमात्रस्य चेत्, इदानीम् अव्यवहितार्धकत्वेपि संयोगसंज्ञा विधेया इति सः आक्षिपति। कस्मिन् पक्षे? एकैकस्य संयोगसंज्ञा इति, प्रत्येकं संयोगसंज्ञा इति पक्षे। प्रत्येकं संयोगसंज्ञा इति पक्षे तत्र अनन्तरलक्षणः विधिः अव्यवहितत्वं नास्ति। तर्हि तत्रापि भवता संयोगसंज्ञा विधेया। भवता नाम केन? यः अव्यवहितार्थकः पूर्वशब्दः इति वदति तन्मतेपि संयोगसंज्ञा विधेया इति। तदानीम् अव्यवहितार्थकः पूर्वशब्दः इति यः कथयति सः स्वमते दोषं वारयति। न वा एष दोषः? कुतः? पूर्वं कथम् आक्षेपः कृतः? प्रत्येकं संयोगसंज्ञा पक्षे। प्रत्येकं संयोगसंज्ञा न, किन्तु द्वयोर्द्वयोः संयोगः। एवञ्च संयोगस्य अपूर्वविधिः, संयोगस्य अपूर्वविधित्वेन पूर्वमात्रस्य विधौ कर्तव्ये। पूर्वमात्रस्य विधिः न भवति, किन्तु पूर्वपरविधिः भवति। पूर्वपरविधित्वेन
संयोगसंज्ञायां स्थानिवत्वस्य प्रसक्तिः नास्ति इति संयोगस्य अपूर्वविधित्वेन अव्यवहितार्थकत्वमते दोषः नास्ति इति अव्यवहितार्थकः पूर्वशब्दः इति यः अभिप्रैति सः स्वमतं समर्थयति। इदानीं सिद्धान्ते स्वकीयं मतं प्रतिपादयति। पूर्वमात्रस्य विधिः, पूर्वमात्रस्य विधिः इत्युक्तौ दोषद्वयमुक्तम्। अवीवदत् वीणां परिवादकेन अवीवदत् ह्रस्वः न प्राप्नोति इति स्थानिवत्वे अयं दोषः वार्यते। क्वि लघुपदात्व चङ् परनिर्ह्रासकुत्वेषु उपसंख्यानं स्थानिवत्व प्रतिषेधः। अतः स्थानिवत्वं नास्ति, अयं दोषः वारितः। गुरुसंज्ञा च, गुरुसंज्ञा संयोगसंज्ञा पूर्वपरविधिः भवति। अतः पूर्वपरविधित्वेन संयोगसंज्ञायां स्थानिवत्वस्य प्रसक्तिः नास्ति। एवञ्च पूर्वमात्रस्य विधौ कर्तव्ये परनिमित्तः अजादेशः स्थानिवत् भवति इति अयं सिद्धान्तपक्षः।